ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णे विशृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विषेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णे विशृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः। अस्मादस्मादितो मुतः। अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया। वायवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः। देवेर्भुवनसुवरीः पुत्रवत्वाय मे सुता। महानाम्नीर्महामानाः महसो महसस्वः। देवे पर्जन्यसुवरीः पुत्रवत्वाय मे सुता। अपास्नुष्टिमपारक्षः। अपास्नुष्टिमपारघम्। अपाघ्रामपचावर्तिम्। अपदेवीरितो हिता। वज्रं देवीरजीतागुश्च भुवनं देवसुवरीः। आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत। शिवानः सन्तमा भवन्तु। दिव्या आप ओषधयः। सुमृडीका सरस्वती माते व्योमसन्दृशी। स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम्। एतैरादित्यमण्डलं सर्वैरेव विधास्यते। सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि। तस्यापाकविशेषेण स्मृतं कालविशेषणं न देवप्रभवात् काचित्। अक्षय्या आस्यन्दते यदा तान्नद्योऽभिसमायन्ति। सोरुस्सती न निवर्तते। एवं नानासमुत्थानाः कालाः संवत्सरगश्रिताः। अनुशश्च महसश्च सर्वे समवयन्त्रितं। सतैः सर्वैः समाविष्टः। ऊरुः सन्न निवर्तते। अधिसंवत्सरं विद्यात् तदेव लक्षणे। अनुभिश्च महद्भिश्च समारूढप्रदुष्यते। संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदुष्यते। पटरो विक्लिदः पिङ्गः एतद्वरुणलक्षणं। यत्रैतदुपदृश्यते सहस्रं तत्र नीयते। एकगुं हि शिरो नानामुखे कृत्स्नं तदुतलक्षणम्। उभयतः सप्तेन्द्रियाणि जल्पितं त्वेव दिह्यते। शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति। शुक्रन्ते अन्यद्यजतन्ते अन्यतु। विषुरूपे अहणेद्यौरिवासि। विश्वाहि माया अवशिस्वधावः। भद्राते पूषन्निहरातिरस्त्विति। नात्र भुवनं न पूषा न पशवः। नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु। एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्द उत्पश्यमानो भवति। इदं पुण्यं कुरुष्वेति तमाहरणं दद्यात्। साकञ्जानागुं सप्तदमाहुरेकजं षडुध्यमा ऋषयो देवजा इति। तेषामिष्टानि विहितानि दामशः स्थात्रे रेजन्ते विकृतानि रूपशः। कोऽनुमर्या अमिधितः सखा सखायमब्रवीत्। जहा को अस्मधीशते यस्तित्याजसखि विदगुं सखायं न तस्य वाच्यपि भागो अस्ति। यदीगुं शृणोत्यलकुगुं शृणोति न हि प्रवेद सुकृतस्य पन्दामिति। ऋतुर्ऋतुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगुंसकावल्गाः शुक्लकृष्णौ शशास्तिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः। अमुनादयतेत्यन्यानु अमोघश्च परिरक्षतः। एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयात्। प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः। ऋतूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेण वर्तते सह निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरीणं कर्मफलं वरुषाभिर्ददतागुं सह अदुःखो दुःखचक्षुरिव तद्मापीयत इव दृश्यते। शीतेन आव्यदयन्निव रुरुदक्ष इव दृश्यते। ह्लादयते ज्वलतश्चैव श्याम्यतश्चास्य चक्षुषी। या वै प्रजा भृगस्यन्ते संवत्सरात्ता भृगस्यन्ते। याः प्रतितिष्ठन्ति संवत्सरेता प्रतितिष्ठन्ति। वर्षाभ्य इत्यर्थः। अक्षिदुःखोऽत्तितस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाद्घनन्नास्ति। ऋभूणा आन्तन्निबोधत कनकाभानिवासागुंसि आहतानि निबोधत। अन्नमस्नीतमृज्मीत अहं वो जीवनप्रदः। एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते। अभिधून्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः। अमुतो जेतुमिषुमुखमिव सन्नद्धाः सहददृशेह अपद्वस्तैर्वस्तिवर्णैरिव विशिखासकपर्धिनः। अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिनीं हेमतश्चक्षुषी विद्यातु। अक्ष्णयोः हक्षिपनोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे। एतावाच प्रवदन्तीः वैद्युतो यान्ति शैशिरीः। ता अग्निपवमाना अन्वैक्षत यह जीविकामपरिपश्यन्नु तस्यैषा भवति। इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रदा आवृणे। अतिताम्राणि वासागुंसि अस्थिवज्नि च विश्वे देवा विप्रहरन्ति। अग्निजिह्वा असश्चत नैव देवो न मर्त्यः। न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः। मातृकच्च न विद्यते दिव्यस्यैकाधनुरात्निः। पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुध्यामशिनः स्वयं। तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते। एतदेव संयोर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः। रुद्रस्य त्वेव धनुरात्निः शिर उत्पिपेष सप्रवर्ग्यो भवतु। तस्माद्यः सप्रवर्ग्येण यज्ञेन यजते। रुद्रस्य सशिरः प्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद। अत्योर्ध्वाक्षोतिरश्चातु शिशिरः प्रदुष्यते नैव रूपं न वासागुंसि न चक्षुः प्रतिदृश्यते अन्योन्यन्तु न हिग्गस्रातः सतस्तद्देव लक्षणम्। लोहितोक्षिषाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषि न्यञ्जलिकां त्वं करोषि निजानुकां निजानुकामेऽन्यञ्जलिका अमीवाचमुपासतामिति तस्मै सर्व ऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद। सकलसंवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति। अवद्रप्सो अगुं सुमतीमतिष्ठतु इयानकृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः सच्याधमन्तम् उपस्नुहितं नृमणामदद्रामिति एतयैवेन्द्रस्थलावृक्ष्या सह असुरान् परिवृश्चति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरो दिवञ्च नैवं विदुषाचार्या आन्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् यत्ऋतुमण्डलानि सूर्यमण्डला आन्याख्यायिकाः अदवोर्ध्वगुंसनिर्वचनाः। आरोगो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोऽष्टमः समहामेरुन्न जहाति तस्यैषा भवति। यत्ते शिल्पं कश्यपरोचनावतु इन्द्रियावत्पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिताः सप्तशाकं तस्मिन् राजानमिति विश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधि निर्धमति प्रस्ताकर्मकृतिवैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेताः सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः अनुस्रविक एव नौ कश्यप इति उभौ वेदयिते न हि सेकुमिह महामेरुं गन्तुम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानं गार्ह्यः प्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गानिहणे तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिर्दक्षिणावाणो ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोताररुद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति। यद्ध्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रन् सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादुतूनान्नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टात ऊर्ध्वं तेषामेषा भवति। चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तु षश्चेति वेदमभ्रन्निविशते वायगुं संवत्सरो मिरः क्वाहक्वेयं देवरात्रि। क्व मासा ऋतवस्त्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्र आन्यपप्रपद्यन्ते विद्युत्सूर्ये समाहिता अनवर्णे इमे भूमिं इयञ्चासौ च रोदसी किग्स्वितत्रान्तराभूतं ये नेमे विधृते उभे ये नेमे विधृते उभे विष्णुना विधृते भूमिम् इति वत्सस्य वेदना इरावती धेनुमती हि भूतं सोऽयवसनी मनुषे दशस्ये व्यस्तभ्नाद्रोदसी विष्णवेते दादद्दपृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव ये तदस्य परायणम् पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमा आश्चतुरुच्यते अनाभोगाः परं मृत्युं पापाः संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्तासतो गृहान् कश्यपादुदिताः सूर्याः पापानि घ्नन्ति सर्वदा रोदस्योरन्तरदेशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः अशातिकाः कृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद सकल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कश्यपस्यातिथिसिद्धगमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अतिथिरिति कश्यपस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपदा राये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नममुक्तिं विदेमेति अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति यदद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलाशिश्च पीतकाश्चिश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रभ्राजमाना व्यवदाताः याश्च वासुकिवैद्युताः रजिताः परुषास्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हिनस्ति य एवं वेद स होवाच व्यासः पाराशर्यः विद्युद्वदमेवाहं मृत्युमयीच्छमिति न त्वकामगुं हन्ति य एवं वेद अध गन्धर्वगणाः स्वानभ्राट् अङ्गारिर्बम्भारिः अस्तः सुहस्तः कृशानुर्विश्वावसुः। मूर्धन्वान् सूर्यवर्चाः कृतृत्येकादशगन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्करोहि नस्ति य एवं वेद गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगधव्याख्याताः ताननुक्रमिष्यामः। वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमे शिमिविद्विषः पर्जन्याः सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति ये तयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्याजिन्वन्ति भूमिं पर्जन्याजिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वतां जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावतां शिवानः प्रदिशो दिशः तच्चयोरावृणीमहे गातुयज्ञायां गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं चेन्नो अस्तु द्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगदव्याख्याताः। सहस्रहृदयं भूमिः परं व्योम सहस्रवृतो अश्विनावुज्जूना सत्यां विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योमा मिथुनन्ता अतुर्यदुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनीध्यौरिवस्तः विश्वाहि माया अवदस्वदावन्तौ भद्रा वा आं पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निदानौ द्या वा भूमि शरदः सगुं सखायौ तावस्विना रासभा आस्वाहवं मे सुवस्पति आगतगुं सूर्यया सह युग्रोहबुज्जुमस्विनोदमेघे रयन्न कश्चिन्ममृवाम् अवाहाः तमोहतुर्नौभिरा आत्मन्वतीभिः अन्तरिक्षप्रबोधकाभिः तिस्रः क्षपस्त्रिरहातिव्रजद्भिः नासत्याबुज्जुमोहतु पतङ्गैः समुद्रस्य दन्वन्नार्ध्रस्य पारे त्रिवीरतैः शतपद्भिः सवितारं वितन्वन्तम् अनुबध्नाति शाम्बरः आपपूरुषम्बरश्चैव सवितारेपसो भवतु यगुं सुतुप्तं विधित्वैव बहुसोमगिरं वसि अन्वेति तुग्रो वक्रियान्तम् आयसूयान् सोमतृप्सुसु ससङ्ग्रामस्तमोद्योत्योतः वाचोघापिपाति ततु सतद्गोभिस्तवा आत्येत्यन्ये रक्षसानन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौस्तो अश्विनां ते एतेऽध्युपृथिव्योः अहरहर्गर्भं तयोरेतौ वस्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ वृत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्माचनीहारश्च। वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते। सेयगुं रात्री गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजयिष्णुप्रजया च पशुभिश्च भवति। य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यः पुण्यस्य वत्सः अध पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषा आं प्रत्नो अभिरक्षति व्रतं महःसमुद्रं वरुणस्तिरो दधे धीरा इच्छे कुरुद्धनुरेष्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासता ब्रह्मादेवानाम् असतः सद्येततक्षुः ऋषयः सप्तात्रिश्च सर्वे त्रयो अगस्त्यश्च नक्षत्रैः संकृतो वसन्नु अथ सवितस्यावास्वस्यावर्तिकामस्य अमीयवृक्षा निहता स उच्च नक्तन्ददृशे गृहसिद्धिवेयुः अदब्धानि वरुणस्य व्रतानि विशिखाश्चन्द्रमा नक्षत्रमेति तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् तत्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरं भगस्य धीमहि अपागोहत सवितातृभीणु सर्वान् दिवो अन्धसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसकम्पुमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजेह क्षियष्ठाहे च मया भूतान्ययक्षतां पशवो मम भूतानि अनुबन्द्योऽस्म्यहं विभुः स्त्रियः सतीः तावुमे पुगुंस आहुः पश्य दक्षान्वान्न विचेतदन्दः कवीर्यपुत्रः स इमाचिकेत यस्ताभिजानाः स पितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वा असश्चताम् ऊर्ध्वमूलमवाक्चाकं वृक्षय्यो वेद सम्प्रति न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः हसितगुं रुदितं गीतं वीणापनपलासितं मृतं जीवं च यत्किञ्चित् अङ्गानि स्नेव विद्धि तत् अतृस्यगतृस्य अस्माज्जाता मे विदूचरन्नु पुत्रो निरुत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवप्रत्यमुञ्चतु सोजिह्वो असश्चतां नैतमृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु विधौ चरित्वा प्रविशेतु तत्सम्भवस्य व्रतम् आतमग्नेरदन्तिष्ठ एका आस्वमेकयोजनम् एकचक्रमेकदुरं वातद्राजिगतिं विभो नरिष्यति नौ व्यधते नास्याक्षो यातु सज्जते यच्वेतान् रोहितागुश्चाग्नेः हृदे युक्त्वादितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्ठये विगुंसत्या च त्रिशुभिश्च वहसे त्रिगुंसता च नुयुद्धिर्वाय विहता विमुञ्च आतनुष्व प्रतनुष्व उद्धमाधमसन्दमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्कृतिं वारादञ्जनयाग्रेऽग्निं य एको रुद्र उच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः। ददन्वेवता इह मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निये मुरिन्नपासिनः निदन्वेवताम् इमीम् अणुभिश्च महद्भिश्च निगृस्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुकु अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागश्च हरिव आगश्च मेधातिथेः मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वाइहागताः वसवपृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदा आश्चेत्येते ताम्रास्वा आस्ताम्रदाः ताम्रवर्णा आस्तदासिताः दण्डहस्ता आक्कादग्धतः इतो रुद्रा आः पराङ्गताः उक्तग्रस्तानं प्रमाणं च पुरयिता बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रदेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेशो वासागुंसि च कालावयवानामितप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्रेव विद्युतिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्दिवम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु सोत्रमाणं महीमूषु अदितिध्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वपरीं देवाम् उपप्रैः सप्तभिः परमार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रैत्पूर्व्यं युगं प्रजायै मृत्यवे ततु परमार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वाग्गुश्चेत्येते हिरण्यगर्भो हगुंसः ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अधपुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापसूनां मम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामापसूनां मम प्राणैरापूरिष्टाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामापसूनां मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति स्वसर्पन्ति च मामे प्रजायामापसूनां मम प्राणैरपप्रसृपतमोऽसृपत इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपतमोऽसृपत इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपतमोऽसृपत अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृप इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृप इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृप ॐ भूर्भुवस्वः एतद्वो मिथुनं माणो मिथुनगुं रेढ्वम्। अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्ताने स्वदेहसा भाणीं रुद्राणामादित्यानागुस्ताने स्वदेहसा भाणीं आदित्यानामादित्यानागुस्थाने स्वदेहसा भाणीं सतागुं सत्यानाम् आदित्यानागुस्थाने स्वदेहसा भाणीम् अविधोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागुस्थाने स्वदेहसा भाणीं ऋभूणामादित्यानागुस्थाने स्वदेहसा भाणीं विश्वेषां देवानाम् आदित्यानागुस्थाने स्वदेहसा भाणीं संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः तस्मयो वो मिथुनं माणो मिथुनगुं रेढ्वम्। आरोगस्य स्थाने स्वदेहसा भाणीं भराजस्य स्थाने स्वदेहसा भाणीं पटरस्य स्थाने स्वदेहसा भाणीं पतङ्गस्य स्थाने स्वदेहसा भाणीं स्वर्णरस्य स्थाने स्वदेहसा भाणीं ज्योतिषीमतस्य स्थाने स्वदेहसा भाणीं विभासस्य स्थाने स्वदेहसा भाणीं कश्यपस्य स्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः आपो वो मिथुनं माणो मिथुनगुं रेढ्वम्। अदवायोरेकादशपुरुषस्यैकादशस्त्रैकस्यां परभ्राजमानानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं विपदातानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं वासुकिवैद्युतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं रजतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं परुषाणागुं रुद्राणागुस्थाने स्वदेहसा भाणीं श्यामानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं कपिलानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं अतिलोहितानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं ऊर्ध्वानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं अवपतन्तानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं वैद्युतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीं प्रभ्राजमानीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं विपदातीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं वासुकिवैदितीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं रजतानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं परुषाणागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं श्यामानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं कपिलानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं अतिलोहितीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं ऊर्ध्वानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं अवपतन्तीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं वैद्युतीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीं ॐ भूर्भुवस्वः रूपाणि वो मिथुनं माणो मिथुनगुं रेढ्वम्। अदाग्नेरष्टपुरुषस्य अग्नेः पूर्वदिश्यस्य स्थाने स्वदेहसा भाणीं जातवेदस उपदिश्यस्य स्थाने स्वदेहसा भाणीं सहोजसो दक्षिणदिश्यस्य स्थाने स्वदेहसा भाणीं अजिराप्रभव उपदिश्यस्य स्थाने स्वदेहसा भाणीं वैश्वानरस्यापरदिश्यस्य स्थाने स्वदेहसा भाणीं नर्यापस उपदिश्यस्य स्थाने स्वदेहसा भाणीं। पङ्क्तिरादसवदग्दिस्यस्य स्थाने स्वदेह सा भाणी विसर्पिण उपदिश्यस्य स्थाने स्वदेह सा भाणी। ॐ भूर्भुवस्वः दिशो वो मिथुनं माणो मिथुनगुं रेढ्वं दक्षिणपूर्वस्यां दिशि विसर्पे नरकः तस्मान्नः परिपाहि। दक्षिणापरस्यां दिश्य विसर्पे नरकः तस्मान्नः परिपाहि। उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि। उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्नः परिपाहि। आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतवित्येते इन्द्रघोषावो वसुभिः पुरस्तादुपददतां मनोजवसो वप्युतृभिर्दक्षिणत उपददतां प्रचेतावो रुद्रैः पश्चादुपददतां विश्वकर्मा व आदित्यैरुत्तरत उपददतां त्वष्टावो रूपैरुपरिष्टादुपददतां संज्ञानं वः पश्चादिति आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवाह्यग्नि एवाहि वायो एवाहि इन्द्रां एवाहि पूषन् एवाहि देवाः। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवीर्भुवनसुवरीः पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः महसो महसस्वः देवे पर्जन्यसुवरीः पुत्रवत्वाय मे सुता अपासुष्णिमपारक्षः अपासुष्णिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितो हिता वज्रं देवीरजीतागुश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशतां भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। केतवो अरुणासश्च ऋषयो वातरसनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधायसं शिवानः सन्तमा भवन्तु। दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति। य एवं वेदां योपामायतनं वेदां आयतनवान् भवति। अग्निर्वा अपामायतनम् आयतनवान् भवति। योऽग्नेरायतनं वेदां आयतनवान् भवति। आपो वा अग्नेरायतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदां आयतनवान् भवति। वायुर्वा अपामायतनम् आयतनवान् भवति। यो वायोरायतनं वेदां आयतनवान् भवति। आपो वै वायोरायतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदां आयतनवान् भवति। असौ वै तपन्नपामायतनम् आयतनवान् भवति। यो मुस्य तपत आयतनं वेदां आयतनवान् भवति। आपो वा अमुस्य तपत आयतनम् आयतनवान् भवति। य एवं वेदां योपामायतनं वेदां आयतनवान् भवति। चन्द्रमा वा अपामायतनम् आयतनवान् भवति। यश्चन्द्रमस आयतनं वेदां आयतनवान् भवति। आपो वै चन्द्रमस आयतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। नक्षत्राणि वा अपामायतनम् आयतनवान् भवति। यो नक्षत्राणामायतनं वेद आयतनवान् भवति। आपो वै नक्षत्राणामायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। पर्जन्यो वा अपामायतनम् आयतनवान् भवति। यः पर्जन्यस्यायतनं वेद आयतनवान् भवति। आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। संवत्सरो वा अपामायतनम् आयतनवान् भवति। यः संवत्सरस्यायतनं वेद आयतनवान् भवति। आपो वै संवत्सरस्यायतनम् आयतनवान् भवति। य एवं वेद योऽप्सुनावं प्रतिष्ठितां वेद प्रत्येव तिष्ठति। इमे वै लोका अप्सु प्रतिष्ठिताः तदेषाभ्यनूक्ता अपागुं रसमुदयगुं सन्नु सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः तं वो गृह्णाम्युत्तममिति। इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः। जानुदग्नीमुत्तरवेधीं खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गस्तीर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमादाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभित एता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्दस्म वा आहुस्यण्डिलाः कमग्निञ्छृणुते सत्रयमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्र्यमग्निञ्चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसुजमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वाण इति य एवासौ यतश्चामुतश्चाव्यतीपाति तमिति योऽग्नेर्मुतूया वेधां मिथुनवान् भवति आपो वा अग्नेर्मिथूयाः मिथुनवान् भवति य एवं वेधाम् आपो वा इदमासंसलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तताम् यदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनूक्ता कामस्तदग्रे समवर्तताधि मनसो रेतप्रथमै यदासीत् सतो बन्धुमसति निरविन्दन्नु प्रतिप्रतीस्या कवयो मनीषेति उपैनं तदुपनमति यत्कामो भवति य एवं वेद सतपोतप्यत सतपस्तप्त्वा शरीरमधूनुत तस्य यन्मागुं समासीत् ततोरुणा केतवो वातरशना ऋषयवदतिष्ठन्नु येन खाः ते वैखानसाः ये बालाः ते बालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीत् मम वैत्मग्मागुंसां समभूतु। नेत्र्यब्रवीत् पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं स सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् भूत्वोदतिष्ठतु तमब्रवीत् त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति स इत आदायापः अञ्जलिना पुरस्तादुपादधातु एवाह्येवेति तत आदित्य उदतिष्ठतु सा प्राची दिकु अदारुणकेतुर्दक्षिणत उपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिकु अदारुणकेतुः पश्चादुपदधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीदिकु अदारुणकेतुरुत्तरत उपादधातु एवाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोऽधीचीदिकु अदारुणकेतुर्मध्य उपादधातु एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्दिकु अदारुणकेतुरुपरिष्टादुपादधातु एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदतिष्ठन्नु सोर्ध्वादिकु या विपृशो विपरापतन्नु ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन्नु तस्मात्ते पराभवन्नु विपृड्बोहिते समभवन्नु तदेषाभ्यनूक्ता आपो हयद्बृहतीर्गर्भमायन्नु दक्षं दधानाय नयन्ते स्वयंभुम् तत इमेऽद्य सृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूतु तस्मादिदगुं सर्वं ब्रह्म स्वयं विति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वावततु आत्मनात्मानं विदायां तदेवानुप्राविशतु तदेषाभ्यनूक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वाः प्रदिशो दिशश्च प्रजापतिप्रथमजारुतस्य आत्मनात्मानमपि संविवेशेति आत्मनात्मानमपि संविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्य तदेवानुप्रविशति य एवं वेद। चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतु स्तनयुत्नुर्वृष्टिः तान् वेवावरुन्धे आतपतिवर्ष्या गृह्णाति ताः पुरस्तादुपदधाति एता वै ब्रह्मवर्चस्या आपः मुखत एव ब्रह्मवर्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवर्चसितरः कोऽप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तीर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतीरिव आकूजतीरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्दवोजस्वितरः सम्भार्या गृह्णाति ता मध्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वा तरसना ऋषयो चिन्वन्नु तस्मादारुणकेतुकः तदेषाभ्यनूक्ता केतवो अरुणासश्च ऋषयो वा तरसनाः प्रतिष्ठागुं शतधाहि समाहितासो सहस्रधाय समिति शतशश्चैव सहस्रशश्च प्रतितिष्ठति। य एतमग्निं चिनुते य उचैनमेवं वेद। जानुदग्नीमुत्तरवेधें खात्वा अपां पूरयति अपागुं सर्वत्वाय पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वा आस्ते यावदेततु यावदेवास्ते तदवरुन्धे कूर्ममुपदधाति अपामेवमेदमवरुन्धे अदो स्वर्गस्य लोकस्य समस्त्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया इति वायुवस्वारश्मिपतयः लोकं पृणच्यद्रं पृणां यास्त्यस्रः परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चशतय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं पृणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजापादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद। अग्निं प्रणीयोपसमादाय तमभितयेत अवेष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति अतः स्माहारुणस्वायम्भुवः सावित्र सर्वोऽग्निरित्यननुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नासिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्र्यमग्निं चिन्वानः कमग्निं चिनुते वैश्वसृजमग्निं चिन्वानः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वानः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वान इति रुषा वा अग्निः रुषाणो सग्गुस्पालयेतु अन्येता आस्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसुक्रतुचिन्वीत उत्तरवेद्याज्ञश्चीयते प्रजाकामश्चिन्वीत प्राजापत्यो वा एषोऽग्निः प्राजापत्या प्रजाः प्रजावान् भवति य एवं वेद पशुकामश्चिन्वीत संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निं चिनुते पशुमान् भवति य एवं वेद वृष्टिकामश्चिन्वीत आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेद आमयाभिचिन्वीत आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिशरग्गश्चिन्वीत वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवच्चसकामस्वर्गकामश्चिन्वीत एतावद्वा वा आस्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वर्षति न दाभेतु अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोत्रपुरीशं कुर्यात् न निष्ठीवेत् न विवसनस्नायात् गुह्यो वा एषोऽग्निः एतस्याग्नेरनतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्नेरनभ्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते य उचैनमेवं वेद। इमानुकं भुवनाशेषधेमां इन्द्रश्च विश्वेश देवाः यज्ञं च नस्त्वन्वं च प्रजां च आदित्यैरिन्द्रः सह शेषधातु। आदित्यैरिन्दः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादीन् प्रतिमुञ्चस्वस्वां पुरं मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नु ते ते देहं कल्पयन्तु मा च तेख्यास्मतीरिषतु उत्तिष्ठतमा स्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तुप्तासः सूर्येण सयुजोषसः युवा सुवासाः अष्टाचक्राणवद्वारां देवानां पौरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुःकीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मा विवेशापराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासिकीं यह चामुत्र चान्वेति विद्वान् देवासुराणुभयाणु यत्कुमारी मन्द्रयते यद्योषिद्यत्प्रतिव्रता अरिष्ठै यत्किञ्च क्रियते अग्निस्तदनुवेधति असृता सश्रुतासश्च यज्वानो येऽप्ययज्वनः स्मर्यतो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुष्माश्च ऋषिभिरधात् पृश्निभिः अपेतपेतविससत्पतातः ये त्रस्तपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्ववसानमस्मै रुमणन्तनुपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारेषु कनीनीषु जारिणीषु च ये हिताः रेतः पीता आण्डपीताः अङ्गारेषु च ये हुताः उभयान् पुत्रपौत्रकान् युवेऽहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्मविलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवोरायोधनं पुत्रानापो देवीरिहायिताम् ऋषीर्ष्णीं गृध्रशीर्ष्णीं च अपेतो निररुतिगुं हतः परिबादग्स्वेतकुक्षं निजगगुं सबलोदरं सतान्वाच्यायया सह अग्नेनाशयसन्दृशः ईर्ष्यासूये बुभुक्षां मन्यं कृत्याञ्च धीधिरे तदेन किगुं सुकावताम् अग्नेनाशयसन्दृशः पर्जन्याय प्रगायतां दिवस्पुत्राय मीरुषे स नो यवसमिच्छतु इदं वच पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्णयः सन्त्वस्मे सुपिप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यपुरुषीणाम् पुनर्मामयित्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितु मां पुनर्द्रविणमयितु मां यन्मेध्यरेतपृथिवीमस्कानुं यदोषधीरप्यसरद्यदापः इदं तत्पुनरादधे दीर्घायुत्वाय वक्षसे यन्मे रेतप्रशिष्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्यस्तिरोदाजायतां तव वैश्रवणः सदा तिरोदेहि सपत्नान्नः ये अपोष्ण्यन्ति केचन त्वास्त्रीं मायां वै श्रवणः रदगुं सहस्रबन्धुरं पुरश्चक्रगुं सहस्राश्वम् आस्तायायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति दनङ्गावो हस्तिहिरण्यमस्वानु असामसुमतौ यज्ञियस्यां। श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ सतद्वाट्टारगमन्तां सगुंहार्यन्नगरन्तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अध बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीः अस्मा प्रविश्यान्नमद्धीति अदतमग्निमादधीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूर्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीदेति अततमग्निमिन्धीत यस्मिन्नेतत्कर्म प्रयुञ्जीत तिरोधा भूः स्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वः स्वाहा तिरोधा भूर्भुवः स्वः स्वाहा यस्मिन्नस्य काले सर्वा आहुतिर्हूता भवेयुः अभिब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीतां परःसुप्तजनाद्वेपि मास्म प्रमाध्यन्तमाध्यापयेतु सर्वार्धाः सिद्ध्यन्ते य एवं वेदां क्षुध्यन्निदमजानतां सर्वार्धान सिद्ध्यन्ते यस्ते विगातुको भ्राता ममान्तर्हृदये श्रितः तस्मा इममग्रपिण्डं जुहूमि समेऽर्धान्मा विवधीतु मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानः सन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी संवत्सरमेतद्व्रतं चरेतु द्यौवामासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिसवनमुदकोपस्पर्शी चतुर्दकालपानभक्षः स्यात् अहरहर्वा भैक्षमस्नीयातु औदुम्बरीभिः समिद्धिरग्निं परिचरेतु पुनर्मामयत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिभूताभिर्द्विक्कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्यायां ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सरायां वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाः काण्डऋषयः अरण्ये धीरन् भद्रं कर्णेभिरिदित्वे महानाम्नीभिरुदकगुं सग्गस्पर्श्यां तमाच आर्यो दद्यात् शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिं एवमपवर्घे धेनुर्दक्षिणां कगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्तिवा एवग्स्वाध्यायधर्मेण अरण्येधीत तपस्वी पुण्यो भवति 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 तपस्वी पुण्यो भवति। ॐ भद्रं कर्णेभिः शृणुयाम देवाः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः।